अथ 47 सर्गः। प्रभातायाम् तु शर्वर्याम् पौरास्ते राघवम् विना शोकोपहत निश्चेष्टा बभूर्हतचेतसः शोकजाश्रुपरिद्यूना वीक्षमाणास्ततस्ततः आलोकमपि रामस्य न पश्यन्ति स्म दुःखिताः ते विषादार्तवदना रहितास्तेन धीमता कृपणाः करुणावाचो वदन्ति स्म मनीषिणः धिगस्तु खलु निद्रान्ताम् ययापहत चेतसः नाद्य पश्यामहे रामम् पृथूरस्कम् महाभुजम् कथम् रामो महाबाहुः स तथापि तथ क्रियः भक्तम् जनमभित्यज्य प्रवासन्तापसो गतः यो नः सदा पालयति पिता पुत्रानि वौरसान् कथम् रघूणाम् सश्रेष्ठस्त्यक्त्वा नो विपिनम् गतः इहैव निधनम् याम महाप्रस्थानमेव वा रामेण रहितानाम् नो किमर्थम् जीवितम् हितम् सन्ति शुष्कानि काष्ठानि प्रभूतानि महान्ति च तैः प्रज्वाल्यचिताम् सर्वे प्रविशामोऽथवा वयम् किम् वक्ष्यामो महाबाहुरनसूयः प्रियम् वदः नीतः स राघवोऽस्माभिरिति वक्तुम् कथम् क्षमम् सा नूनम् नगरी दीना दृष्ट्वास्मान् राघवम् विना भविष्यति निरानन्दा सस्त्री बालवयोधिका निर्यातास्तेन वीरेण सह नित्यम् महात्मना विहीनास्तेन च पुनः कथम् द्रक्ष्याम ताम् पुरीम् इतीव बहुधा वाचो बाहुमुद्यम्यते जनाः विलपन्ति स्म दुःखार्ता हृतवत्सा इवाग्र्यगाः ततो मार्गानुसारेण गत्वा किञ्चित्ततः क्षणम् मार्गनाशाद्विषादेन महता समभिप्लुताः रथमार्गानुसारेण न्यवर्तन्त मनस्विनः किमिदम् किम् करिष्यामो दैवेनोपहता इति तदा यथा गतेनैव मार्गेण क्लान्तचेतसः अयोध्यामगमन् सर्वे पुरीम् व्यथितसज्जनाम् आलोक्य नगरीम् ताम् च क्षयव्याकुलमानसाः आवर्तयन्त ते श्रूणि नयनैः शोकपीडितैः एषा रामेण नगरी रहिता नातिशोभते आपगा गरुडेनेव ह्रदा दुद्धृतपन्नगा चन्द्रहीनमिवाकाशम् तोयहीनमिवार्णवम् अपश्यन्निहतानन्दम् नगरम् ते विचेतसः ते तानि वेश्मानि महाधनानि दुःखेन दुःखोपहता विशन्तः नैव प्रजग्मुः स्वजनम् परम् वा निरीक्ष्यमाणाः प्रविनष्टहर्षाः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 47 सर्गः।